पाटलिपुत्र अक यस्येति च इति अकारलोपे किं भवति? पाटलिपुत्रक इति भवति। पाटलिपुत्रक इति शब्दः भवति। तत्र ईकारान्तस्य उदाहरणमस्ति, अपरमस्ति ईकारान्तस्य उदाहरणमस्ति काकन्दकः इति उदाहरणं। काकन्दकः नाम ग्रामस्य नाम अस्ति काकन्दी इति ग्रामः। ग्रामः अस्ति काकन्दी इति ग्रामः। काकन्दी इति ग्रामः। काकन्दी इति ग्रामः भवति। काकन्दी ग्रामे भवः। काकन्त्यां भवः अथवा काकन्त्यां जातः। काकन्त्यां भवः अथवा काकन्त्यां जातः इत्यर्थे काकन्दी शब्दात् किं भवति? बुञ् प्रत्ययः। बुञ् प्रत्ययः। काकन्ती वु अक आदेशः। काकन्ती अक यस्येति च इति कारलोपः। तर्हि काकन्त अक काकन्तक काकन्तकः इति पदं। काकन्तकः। जनपद तदवध्योश्च इति अग्रिमं सूत्रम्। जनपद तदवध्योश्च। जनपदस्य तद् अवधेः च। अवधे इति सीमा, अवधि इति मर्यादा, सीमा। जनपदवाचिनः तद् अवधिवाचिनश्च, अर्थात् तस्य सीमा, तस्य मर्यादा इत्यर्थे च इति तादृशशब्देभ्यः च। तदेव तत्र उक्तं। जनपद जनपद तदवध्योश्च इति। जनपद तदवध्योश्च। जनपद तदवध्योः च इति द्विपदं सूत्रम्। जनपद तदवध्योः इति द्विपदं सूत्रम्। उञ् इति अनुवर्तते, वृद्धात् इति अनुवर्तते, देशे इति अनुवर्तते। उञ् वृद्धात् देशे इति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च अधिकारः। जनपदवाचक शब्दाः जनपदवाचिनः पुनः जनपद अवधिवाचिनश्च इति भवति। जनपदवाचिनः तद् अवधिवाचिनश्च। अवधि इति सीमा, मर्यादा इत्यादि अर्थः अवधि। स च असौ अवधिः तदवधिः इति विग्रहः। स च असौ अवधिः इति तदवधिः। स च असौ अवधिः इति तदवधिः। जनपदश्च असौ तदवधिश्च इति जनपद तदवधी तयोः इति जनपद तदवध्योः इति विग्रहः। कथं भवति? स च असौ अवधिः इति तदवधि, जनपदश्च असौ तदवधिश्च इति जनपद तदवधि, तयोः इति जनपद तदवध्योः इति। अर्थात् जनपदवाचिनः तदवधिवाचिनश्च वृद्धात् किं भवति? बुञ् प्रत्ययः स्यात् इत्यर्थः। बुञ् प्रत्ययः इत्यर्थः। उदाहरणं तत्र जनपदवाचिनः उदाहरणमस्ति आदर्शकः इति। आदर्शकः, आदर्श इति एकः जनपदस्य नाम अस्ति, ग्रामः नास्ति, जनपदमस्ति, पुरातनं जिल्ला।
आदर्शजनपदः। तर्हि आदर्शजनपदम् इति आदर्शे भवः, आदर्शो नाम जनपदः, आदर्शो नाम जनपदः, तत्र भवः अथवा तत्र जातः इत्यर्थे आदर्शे जातः, आदर्शे भवः वा इत्यर्थे जनपद तदवध्योश्च इति सूत्रेण तत्र किं भवति, गुञ् प्रत्ययः स्यात्। वृद्धसंज्ञा अस्ति तत्र, आ इति अस्ति खलु, आ इति वृद्धसंज्ञा अस्ति। तर्हि तत्र किं भवति, गुञ् प्रत्ययः भवति। गुञ् प्रत्ययः भवति चेत्, गुञ् प्रत्ययः भवति चेत् अकादेशः भवति, सर्वं समानं। पुनः आदर्शकः इति रूपं भवति। आदर्श अक, आदर्श अक, आदर्शकः। अवधि, तद् अवधि इत्यस्य कृते अपरम् उदाहरणं दत्तं, तत्र त्रैगर्तकः इति उदाहरणं। त्रिगर्तदेशस्य मर्यादायाम् अवधौ भवः इत्यर्थे त्रैगर्तकः इति शब्दः। त्रिगर्ते जातः परन्तु अवधिवाचकः अस्ति तत्र, अर्थात् सीमा इत्यर्थे, मर्यादा इत्यर्थे किं भवति, त्रिगर्तजनपदस्य अवधि त्रैगर्तकः इति शब्दः। त्रिगर्तशब्दः, तस्य अवधि इत्यर्थे त्रैगर्तशब्दः। त्रैगर्तशब्दात् गुञ् प्रत्ययः। मूलशब्दः त्रिगर्तः, तस्य त्रिगर्तशब्दस्य अवधि इत्यर्थे त्रैगर्तः इति शब्दः, अण् प्रत्ययान्तः। त्रैगर्तशब्दात् पुनः किं भवति, गुञ् प्रत्ययः भवति। त्रैगर्त गुञ्, त्रैगर्त गुञ्। त्रिगर्थो नाम जनपदविशेषस्य अवधिः जनपदत्वेन सिद्धावपि त्रिगर्तशब्दे परमपि गर्तोत्तरपदात् छ बाधितुम् इह तदवधिग्रहणम् इति। तत्र गर्तोत्तरपदात् तत्र किं भवति, त्रिगर्तशब्दः अस्ति, तत्र गर्तोत्तरपदात् किं भवति, छ प्रत्ययस्य बाधनार्थं तदवधिग्रहणम् इति। अन्यथा वृद्धाच्छः इति तत्र किं भवति, छ प्रत्ययः भवितुम् अर्हति स्म इति तस्य मनोरमा। अस्तु, चिन्ता नास्ति, अग्रे गच्छामः। त्रैगर्त अक, त्रैगर्तक। अवृद्धादपि बहुवचनविषयात् इति अग्रिमं सूत्रम्। अवृद्धादपि बहुवचनविषयात् इति, अत्र वृद्धसंज्ञा नास्ति चेदपि इति, अवृद्धादपि बहुवचनविषयात्। जनपद तदवध्योः इति अत्र अनुवर्तते, गुञ् प्रत्ययः अनुवर्तते, देशे इति अनुवर्तते, वृद्धात् इति अनुवर्तते। तर्हि शेषे तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि तत्र अर्थात् वृद्धसंज्ञक अवृद्धसंज्ञक जनपदम् अथवा वृद्धसंज्ञक अवृद्धसंज्ञक तस्य अवधिसूचक बहुवचन विषयक प्रातिपदिकेभ्यः किं भवति, गुञ् प्रत्ययः भवति। चत्वारि लक्षणानि भवन्ति, पश्यतु। अवृद्धात् वृद्धात् च जनपद तदवधिवाचिनः बहुवचन विषयात् प्रातिपदिकात् गुञ् प्रत्ययः स्यात् इति। पश्यतु, एकं तु वृद्धसंज्ञक जनपदवाची, अवृद्धसंज्ञक जनपदवाची, द्वितीयं वृद्धसंज्ञक तदवधिवाची, अवृद्धसंज्ञक तद अवृद्धवाची, बहुवचनविषयकः। यत्र बहुवचनं भवति तत्र बहुवचनविषयात् किं भवति, तत्र गुञ् प्रत्ययः भवति इति तस्य
सूत्रस्य आशयः। आवृद्धात् वृद्धात् च जनपद तदवधिवाचिनः बहुवचनविषयात्, यत्र बहुवचनविषयः भवति बहुवचनविषयात् प्रातिपदिकात् मुञ्प्रत्ययः भवति इत्यर्थः। अवृद्धाद् अणः वृद्धात् छस्य च अपवादः। एतत् सूत्रम् अवृद्ध उदाहरणात् अण् तस्य अपवादः, वृद्धपदानाम् उदाहरणात् छ प्रत्ययस्य अपवादः। अर्थात् शेषे अण् इति अणः अपवादः एतत् सूत्रम्, वृद्धात् छः इति सूत्रस्यापि अपवादः एतत् सूत्रम्। तर्हि पश्यतु, एकैकं शब्दं चत्वारि उदाहरणानि भवन्ति। इदानीं चत्वारि उदाहरणानि भवन्ति। अवृद्ध जनपदं, पुनः अवृद्ध जनपद अवधि, वृद्ध जनपदं, वृद्ध जनपद अवधि इति चत्वारि उदाहरणानि भवन्ति। प्रथमम् अवृद्धात् जनपदात् इत्यस्य उदाहरणं पश्यामः। अवृद्धात् जनपदात् मनोरमाकारः किमपि न उक्तवान् अस्ति। अग्रे वयमेव पश्यामः। तर्हि आङ्ककः इति उदाहरणम्। आङ्ककः इति उदाहरणं तत्र किमस्ति? आङ्ककः इत्यस्य कः अर्थः? अङ्गाः। अवृद्धः अस्ति, जनपदमस्ति, अङ्गशब्दः बहुवचनम्। अङ्गेषु भवः इति बहुवचनान्तशब्दः। अङ्गेषु बहुवचनमिति आवश्यकमस्ति। अङ्गेषु भवः बहुवचनवाची शब्दः। अङ्गाः जनपदः, जनपदस्य नाम अस्ति अङ्गाः। तत्र भवन्तः जानन्ति कथम् एतत् बहुवचनं भवति इति। यदा पश्यतु, वयं पठितवन्तः एतत् अङ्गशब्दात् अण् प्रत्ययः भवति। अण् प्रत्ययः भवति चेत् जनपदे लुप् इति सूत्रेण, जनपदे लुप् इति सूत्रेण किं भवति? जनपदे लुप् इति सूत्रेण तत्र लुप् लोपः भवति। लुप् लोपः भवति। एकनिमेषः, मम मम तत्र कोऽपि आगतः अस्ति। तत्र एवमस्ति, जनपदे लुप् इति सूत्रेण तत्र लुप् लोकः भवति। अनन्तरं युक्तवद् व्यक्तिवचने इति सूत्रं स्मरति खलु? युक्तिवद् व्यक्तिवचने इति सूत्रेण तत्र बहुवचनत्वं तत्र तिष्ठति। तत्र बहुवचनत्वं तत्र विषयकमस्ति इति कृत्वा तद् बहुवचनत्वं तत्र तिष्ठति। तर्हि बहुवचनविषयः अस्ति एषः। तेन कारणेन तत्र किं भवति? अङ्गशब्दः वस्तुतः बहुवचनविषयः अस्ति, बहुवचनविषयः अस्ति, परन्तु वृद्धसंज्ञा नास्ति। तो अङ्गशब्दात् वुञ् प्रत्ययः। अङ्गशब्दात् वुञ् प्रत्ययः। अङ्गेषु, अङ्गशब्दः इदानीं बहुवचनविषयः अस्ति इति स्मारयितुम् अहम् एतत् सर्वम् उक्तवान्। कारण पूर्वं वयं पठितवन्तः, एतत् सर्वं पठितवन्तः, कदाचित् विस्मृतवन्तः च। परीक्षां करोमि इदानीं, केवलं प्रवचनं न भवेत्। पञ्चतन्त्रवर्गः नास्ति एषः, एषः व्याकरणवर्गः अस्ति। तर्हि कारणम् अग्रिमे वर्षे एतत्तु केवलं भवतां निरञ्जनस्य सिम्रन् द्वयोः कृते अस्ति परीक्षा, अन्येषां नास्ति। अन्ये प्रवचनं शृण्वन्तु, चिन्ता नास्ति। भवतोः द्वयोः कृते मया मार्क् देयं भवति खलु? तर्हि भवन्तः किं पठितवन्तः इति अहं कथं जानामि? अस्तु, वस्तुतः भवतोः द्वयोः विषयः, अन्येषां प्रवचनमस्ति अन्येभ्यः। अस्तु, अङ्ककः, आङ्ककः आदिवृद्धि, तत्र आङ्ककः योरनाकौ अकादेशः, अङ्ग अक आदिवृद्धि आङ्ग अक यस्य दिच इति अकारलोप आङ्कक इति। अद्य अस्माभिः सह वैदेही अपि अस्ति। वैदेही अद्य स्पेशल् गेस्ट् अस्ति। अस्तु, आङ्कक इति शब्दः। तदनन्तरं पुनः अग्रिमम् अवृद्धात् जनपद अवधि इति। अवृद्ध, इदानीम् अवृद्ध जनपदस्य उदाहरणम् अभवत्।
अवृद्धाद् जनपद अवधि आजमीठकः इति उदाहरणम् आजमीठकः आजमीठः इति शब्दः अजमीठ शब्दः अजमीठ इति शब्दः कदाचित् अजमीठ इति अजमीर् स्यात् अजमीठ शब्दः अजमीर् स्यात् अजमीठ इति शब्दः सत्यम् अत्र लिखितमस्ति वर्तमानकाले अजमीर् इति लिखितमस्ति अजमीठ इति अजमेर् अजमीठ शब्दः अजमीठ शब्दात् अजमीठेषु भवः इत्यर्थे अजमीठेषु भवः इत्यर्थे अजमीठ शब्दात् वु ञित् अस्ति इति कृत्वा तद्धितेष्वचामादेः आदिवृद्धि आजमीठ वु वु इत्यस्य स्थाने अक आदेशः इवोरनाकौ आजमीठ अक आजमीठक यस्यति चैते अकारलोपः आजमीठकः इति उदाहरणम् अस्तु पुनः इदानीम् अवृद्धस्य उदाहरणम् अभवत् द्वयम् इदानीं वृद्धाद् जनपदात् इत्यस्य दार्वकः दार्वकः वा दार्वा इति प्रदेशः दार्वा अत्रैव दार्वा अस्ति महाराष्ट्रे एव अस्माकं विदर्भे अस्ति दार्वा कुत्रचित् एकः प्रदेशः अस्ति दार्वा इति यवत्माल् पार्श्वे कुत्रापि दार्वा अस्ति तर्हि दार्वा दार्वा इत्यत्र यद्भवति दार्वासु भवः दार्वासु भवः वृद्धसंज्ञा अस्ति तत्र एतस्य उदाहरणमस्ति वृद्ध जनपदस्य उदाहरणं वृद्ध बहुवचन विषयक जनपदं दार्वासु भवः इत्यर्थे दार्वक स्पष्टं प्रक्रिया तु स्पष्टं पुनः वृद्धाद् जनपदावधेः इत्यस्य उदाहरणमस्ति कालञ्जरकः इति उदाहरणं कालञ्जरः इति प्रदेशः कालञ्जरः कालञ्जरः इति प्रदेशे यद् भवति कालञ्जरेषु जातः इत्यर्थे कालञ्जरक इति भवति कालञ्जरक इति कालञ्जरक इति वृद्धशब्दः वृद्ध अस्ति सीमा अस्ति कालञ्जरस्य सीमा मध्ये अभवत् इति कालञ्जरशब्दात् वुञ्प्रत्ययः अकादेशः अकारलोपः कालञ्जरक इति विषयग्रहणं किं बहुवचन विषयग्रहणं किमर्थं कृतम् इति अहमेवं पश्यामि इदानीं 7:30 अभवत् अहम् इदानीम् अत्र समापयामि एतस्य विषयग्रहणस्य विवरणं श्वः करिष्यामि श्वः 6:30 अद्य